सम्यन्तु द्वासा स्तौमाः स छन्दसयावृतः स प्रमारिकया सप्तदेव्याः पूर्वे कम्पन्तामनुद्रसधेरा अन्वाले वीरेरथ्यौ नरस्मिन्नां जजाग्रतौ दूरमुदयति देवं तदु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिकं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जैनकर्माण्यपशो मनीखिनो जगे कृणवन्ति विदधे कुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतज्योतिरन्तरमृतं प्रजासो यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन स्रवं मौजेन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजगुंकि यस्मिन् प्रतिष्ठिता रत्ना भाविवाराः यस्मिन् शतगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरस्वानिव जन्मनुख्यानैनि जते भेषु प्रभाजिनैवारत्प्रतिष्ठं जदचिरं जविष्टं तन्मे मनः शिव